शरी गुरुभ्यो नमः ॐ तत्सत् ॐ गनानां त्वं गणपतिं गना हवामहे कविं कविनामुपमश्ववस्तमं ज्येष्ठराजं ब्राह्मणान् ब्राह्मणस्पत आनः श्रिन्नं श्री श्रीमहागणपत नम एक महाकाय लंबोदरंगजाननम विघ्न विनाशक प्रणम्यहम गुरुर्ब्रह्मा गुरुर्देव गुरदेवेश गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरीनारायणी नमोऽस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणि नमोऽस्तु ते शरणागत परित्राण परायने सर्वैर्ति हरे देवी नारायणी नमस्त ओ मयूरकुक्कुटवृत्ते महाशक्तिधरे नघे कौमरूपंस्थ नारायणी नमोस्तुते अथ षष्ठ्युपाख्यानवर्णनम् नारद उवाच अनेकानं च देवीनां श्रुतमाख्यनमुत्तमम् अन्यसञ्चरितं ब्रह्मन्वद वेदविदं वरनारायण उवाच सर्वासर विप्रेदसूच पृथक् पृथक पूर्वोत्ता का मीछी नारद च मनसा प्रकृते कला उत्पत्तिमा संचरिता श्रोतमीछित नारायण उवाच षष्ठांशा प्रकृतिर्या च सा च षष्ठीप्रकीर्तिता बालकानामधिष्ठात्री विष्णुमाया च वालदा मातृकासु च विख्याता देवसेनाभिदा च सा प्राणाधिका प्रिया भार्याच च सुव्रता आयुःप्रदा च बालानं धतृरक्षणकारिणि सततं योगेन सिद्धियोगिनि तस्या पूजाविधिं ब्रह्मन्नीतिहासमिदं श्रृणु यच्छुतं धर्मवक्त्रेण सुखदं पुत्रदं परं राजप्रियव्रतश्चासि स्वयंभुवमनःसुतः योगीन्द्र नो बहद्भर्यं तपस्या सुरतः सदाज्ञया च यत्नेन कृतदारो बभूवः सुचिरङ्कृतदारश्च न लेभे तनयं मुने पुत्रेष्टि यज्ञं तं कारया कारयामस कश्यपः मालिन्यैतस्य कन्ता वै मुनिर्यज्ञ च ददौ भुक्त्वा च तञ्चरुं रुङ्क्तस्याः सद्यो गर्भो बभूवः दधारतं सा देवी दैवं द्वादशवत्सरं ततः शुशावसा कनकप्रभं। कुमारङ्कनकप्रभं सर्वायवसम्पन्नं मृतमुत्तरलोचनं तं दृष्ट्वा रुरुदः सर्वा नर्यश्च बन्धवस्त्रियः मूर्छामवाप तन्माता पुत्रशोकेन भूयसा ययौ राजा गृहीत्वा मुने रुरोद तत्र कन्तारे पुत्रं कृत्वा स्ववक्षसि बालकं राजा प्रणंस्त्यक्तुं समुद्यतः ज्ञानयोगं विशस्मारपुत्रशोकात्सुदारुणात् एतस्मिन्नस्तरे तत्र विमानं च ददर्शसः एतस्मिन्नन्तरे तत्र विमानं च ददर्शसः शुद्धस्फटिकसङ्काशङ् मणिराजिविनिर्मितं तेजसा शश्वच्छोभितं ददर्श तत्र देवीञ्च कमनीयं मनोहरं श्वेतचम्पकवर्णाभं शश्वत्सुस्थिरयौवनं ईषधस्य प्रसन्नस्य रत्नभूषणभूषितम् कृपमयी योग सिद्धं भक्त अनुग्रह कातरम दृष्ट्वा तं पुरतो राजा तुष्टव परमादरम चकार पूजनं तस्या विहाय वलकं भुवे पप्रच्छ राजा तं तुष्टं ग्रीष्म सूर्य समप्रभम तेजसा ज्वलितं शान्तं कंतं स्कंदस्य नारदा राजोवाच का त्वं शुशोभने कान्ते कस्य कान्तसी सुव्रते कस्य कन्यावरारोहे धन्यमन्या च योषितां नृपेन्द्रस्य वच श्रुत्वा जगन्मङ्गलचण्डिका उवाच देवसेना सा देवनं रणकारिणी देवनं दैत्यग्रस्तानं पूरसेन बभूवसा जयं ददौषा देवसेना च तेन सा श्रीदेवसेनो वच ब्रह्मणो कन्या कन्यादेवसेनाहमीश्वरे सृष्ट्वा मां मनसाद्धाता ददौ भूमिप भूमिपमातृकासु च विख्याता स्कन्दभार्या च सुव्रता विश्वे विख्याता षष्ठांशः प्रकृतेः परा अपुत्राय पुत्रदाहं प्रियदात्र्यप्रियाय च धनदाहंग दरिद्रेभ्य कर्मिभ्य स्वकर्मदा सुखंगुखें भयंशोक हर्ष मंगलमेच विपत्तिश्च विपत्ति कर्मण कर्मण कर्मणा वंशन वंशहीनः कर्मण कर्मणा कर्मण कर्मणा चिरजविनः कर्मना गुण न वंशचैवा कर्मना चंगहि न कहा कर्मना वहु भार्यस्च भार्या हि नस्चा कर्मना कर्मना रूप बंधार्मि रोगि सश्वत्स्व कर्मना कर्मना चै भवेद्यादि कर्मना रोग्या मेवचा तस्मत कर्मा परंग्राजं सर्वे भ्यस्च श्रुताः श्रुतम् इति वा मुक्तवा सादेवी ग्रहितवा वलकं मुने महाज्ञानेन सा देवी जीवया मसलिलया राजा ददर्श ददर शतंगवालं सस्मितं देवसेना च पश्यंतं ऋपामाप्रित्य सा तदा गृहित्वा वालकंग देवी गगनंगंत मुत्यता पुनस्तुष्ट्वा व तांगराज शुष्क कंठोष्ठ तालुकः ऋप स्तोत्रेण सा देवी পরিতुष्ट बभूवः देव्युवाच उवाच तं नृपं ब्रह्मन् कर्म कर्मनिर्मितं त्रिषु लोकेषु त्वं राजा सुतः मम पूजां च सर्वत्र कारयित्वा स्वयं कुरु तदा दस्यामि पुत्रं ते कूलपद्मं मनोहरं सुव्रतं नाम विख्यातं गुणवन्तं सुपण्डितं जातिस्मरञ्च योगीन्द्रं नारायणकलात्मकं शतक्रतुकरं श्रेष्ठं क्षत्रियानञ्च वन्दितं धृतवन्तं वलं शुभं धनीनं गुणिनं शुद्धं विदुषं प्रियमेव च योगिनं ज्ञानिनं चैव सिद्धिरूपं तपस्विनं यशस्विनं नञ्च लोकेषु दातरं सर्वसम्पदा इत्येवमुक्त्वा सा देवी तस्मै तद्वालकं ददौ राजा चकार स्वीकार पूजाथ प्रियव्रत जगाम देवी स्वर्गच दत्वा तस्म शुभंगरं आजगाम सहमत स्वगृहंगन सह आगत कथयामास वृत्ता हेतु शुवा बभूबु संतुष्टा वर नार्च नारद मंगलकारयासुत्र हेतु देवीं च पूजयामास ब्राह्मणेभ्यो धनं ददौ राजा च प्रतिमासेषु महोत्सवम् षष्ठ्या देव्याश्च यत्नेन कारयामस सर्वतः वालानां सूति कागारे षष्ठे यत्न पूर्वकम् तत्पूजं कारयामास चैक विंशति वासरे वालानां शुभ कार्ये च सुभन्ना प्रशने तथा सर्वत्र वर्धयामास स्वयमेव चकारः ध्यान ध्यानपूजा विधानं च स्तोत्रं मर्तो निशामय यछ्रुत धर्म कौथो कौतुमुक्च सुव्रत शालग्र घटे वात वटमूलथवा मु भिथंपुत्लिका पूज यद्वाचक्षण षं प्रकृत शुद्धं प्रतिष्ठाप्य सुप्रभा सुपुत्रादंच शुभदंग दया रूपं जगत प्रसुम श्वेत चंपक वर्णा भंग रत्न भूषण पवित्र रूपं परमं देवसेनं परं भजे इति द्यत्वा श्वशिरसि पुष्पं दत्वा विचक्षणः पुनर्द्यत्वा च मूलेन पूजयेत् सुव्रतं सतिं पद्यार्घ्याच मनीयैश्च गंधपुष्प प्रदीपकैः नैवद्यैर्वीविधैश्चापि फलेन शुभने न च ओङ्ह्रींषष्ठि स्वाहेति विधिपूर्वकम् अष्टाक्षरं महामन्त्रं यथाशक्ति जपेन्नरः तत स्तुवाच प्रणमे भक्ति युक्त सहिता स्त्रो साम वेदोक्त वरं पुत्रफलप्रदं प्रदम अष्टाक्षर महामंत्र लक्षज तत सुपुत्र स लभे न्यून मिथ्या कमलोद्भव स्त्र श्रेणु मुनिश्रेष्ठ सर्व काम शुभ प्रदंच गुणं वेदशु नारद नमो देव्ये इ महादेव्ये इ नमो नमः शुभाये इ देवसेनाये इ नमो नमः वरदाये इ पुत्रदाये नमो नमः सुखदाये इ मोक्षदाये इ नमो नमः सृष्टेः षष्ठांशरूपायै सिद्धायै च नमो नमः मायायै सिद्धयोगिन्यै षष्ठी दिव्यै नमो नमः सारायै शारदायै च परादिव्यै नमो नमः बालाधिष्ठातृदेव्यै च षष्ठीदेव्यै नमो नमः कल्याणदायै फलदायै च कर्मणम्

बंदीतायै ऋणं सदा हिंसा क्रोध वर्जितायै षष्ठी दिव्यै नमो नमः धनं देहि प्रियं देहि पुत्रं देहि सुरश्वरे मानं देहि जयं देहि द्विशं जयहि महेश्वरे धर्मं देहि यशो देहि षष्ठी दिव्यै नमो नमः देहि भूमिं प्रजं देहि विद्यां देहि सुपूजिते कल्याणं च जयं देहि षष्ठी दिव्यै नमो नमः ईति देविन् च संस्तुय लेभे पुत्रं प्रिय यशश्वी नञ्च राजेन्द्रं षष्ठी दिव्यः प्रसादतः षष्ठी सूत्रमिदं ब्रह्मन् यः श्रिनोति तु अपुत्रो लभते पुत्रं वरं सूचिरजीविनं वर्षमे कञ्च यो भक्त्या संपूजयित्यं श्रिनोति च वर्ष में कन्चयो भक्तिया संपुच्येदं श्रीनोतिचा सर्व पापाद्विनिर्मुक्तो महावंध्या प्रसूयते वीरं पुत्रंच गुनिंग विद्या वंतं यशस्विनं सूचिरायुष्य वंतंचा सूते देवी प्रसादता काकवंध्या च यानारी मृतवत्सा च याभवत वर्षं श्रुत्वा लभेत्पुत्रं प्रसादतः रोगयुक्ते च बाले च पीतमाता शृणोति चेत् मसेनमुच्यते वालः प्रसादतः इति भागवते महापुराणे नवमस्कन्धे षष्ठ्युपाख्यानवर्णनं नाम षट्चत्वारिंशदध्यायः ओम तत्सत् ओम यदक्षरं परिभ्रष्टं मात्रहीनञ्च यत् भवेत पूर्णं भवतु तत् तत्प्रसादत् सुरेश्वरे ओम तत्सत्